नमो नमो मित्राणि सिद्धान्तकौमुद्याः भवादिप्रकरणपाठे भवतां सर्वेषां स्वागतम् अस्ति। अद्य 65-अधिक-100तमः पाठः प्रारभ्यते। विगते पाठे टल ट्वल वैक्लव्ये एतयोः धातवोः रूपाणि निगदितानि। यद्यपि एतौ धातु वैक्लव्ये अर्थे निगदितौ, वैक्लव्यं नाम भयादिजनिता या व्यग्रता, व्यग्रीभवनं तत्र वर्तते। तथापि लोके स्वपक्षतः, स्वसिद्धान्ततः, स्वविचारतः स्खलने, चलने अपि प्रयुज्यते। हिंदी भाषायाम अपि टल गया, टाल दिया, अपने मत से टल गया। यो न टलति सः अटलो भवति स्थिरः। स्वसिद्धान्ते यः स्थिरः सः अटलः इत्युच्यते। इसका सिद्धांत अटल है, अडिग इत्यर्थे प्रयुज्यते। तस्मिन्नेव प्रसंगे पूज्य श्री गुरुचरणानां त्रिपथगा काव्यतः भारत वैभवम् इति शीर्षके श्री अटल बिहारी वाजपेयी पूर्व प्रधानमंत्री महोदयस्य वर्णन विषये एकं श्लोकम् उद्धर्तुं प्रायत्यत। सः श्लोकः इत्थमस्ति: स्वपक्षतो न टलतीति हेतोः ख्यातो जगत्यामटलो विहारी। यह स्वपक्षतः न टलति, तस्मात् कारणात् यह संसारे अटल विहारी इति नाम्ना ख्यातः। त्यक्तासनो राष्ट्रहितैषणायां राजत्यलं कुंठित भारतारिः। कुंठिताः, कुंठितीकृताः भारतारयः, भारतशत्रवः सर्वेपि येन शासकेन स कुंठित भारतारिः यश्च राष्ट्रहिते स्वकीयम् आसनं पदम् अपि परित्यक्तुं संकोचं न आदधे। सर्वप्रथमं तस्य शासनं 13 दिनात्मकम् आसीत्। त्रयोदशे एव दिवसे विश्वास प्रस्ताव माध्यमेन तस्य शासनं निपतितं संजातं। झटिति गत्वा राष्ट्रपति भवने स्वत्यागपत्रं लिखितवान्। स एव अर्थः विवृतः त्यक्तासनो राष्ट्रहितैषणायां। राष्ट्रहितं तस्य कृते सर्वोपरि आसीत्, न स्वासनं, स्वपदम्। तत्रैव श्लोके राजधातोः अपि प्रयोगः अस्ति, राजति। पूर्वं राजधातुः आगतः राजऋदीप्तौ, उभयपदी अस्ति। परस्मैपदे राजति, आत्मनेपदे राजते इत्यपि भवति। द्वयोः धात्वोः प्रयोगः तत्र वर्तते, टलति, राजति। अग्रे चलामः। अग्रे अस्ति स्थल स्थाने, स्थाने स्थितौ। स्थितौ अर्थे अयं धातुः सोपदेशः। धात्वादेश सः सः इति मूर्धन्यषकारस्य दन्त्यादेशे निमित्तापाये नैमित्तिकस्याप्यपायः इत्यनया परिभाषया ष्टुत्व निवृत्तौ ठकारस्य स्थाने
थकारः औपदेशिको वर्णः आगच्छति तर्हि धातुरूपं जायते स्थल। स्थल इति धातोः रूपाणि लटि स्थलति, लिटि तस्थाल तस्थलतु तस्थलुः, लुटि स्थलिता लिटि स्थलिष्यति, लोटि स्थलतु, लङि अस्थलत्, विधिलिङि स्थलेत्, आशीर्लिङि स्थल्यात्, लुङि अस्थालीत्। अतोल्रान्तस्य इति नित्यं वृद्धिः। लिङि अस्थलिष्यत्। अग्रे अस्ति हल विलेखने। विलेखनं हलेन पृथिव्याः उत्खननम् उत्कर्षणम्। अतएव यह विलिखति सः हल इत्युच्यते। कृषकाः हलेन पृथिवीं विलिखन्ति स्म। इदानीं तु ट्रैक्टर माध्यमेन। ग्रामे अपि सर्वत्र सर्वत्र ट्रैक्टर मतां पर्वतेषु यत्र यत्र सोपानाकाराः भवन्ति क्षेत्राकाराः तत्र न सम्भवति, परन्तु समप्रदेशेषु ग्रामेष्वपि सर्वत्र कृषिस्तु ग्रामेषु एव भवति, नगरेषु तु न भवति। तत्र कृषकाः ट्रैक्टर माध्यमेन क्षेत्रं कर्षन्ति। विलेखने अर्थे हल धातुः वर्तते। अस्य रूपाणि लटि हलति, लिटि जहाल जहलतुः जहलुः। यत्वाभ्यास लोपौ न भवतः। कुतः? यतोहि लण्निमित्तादेशादिकं भवति। हकारस्य कुहोश्चु इति चुत्वेन झकारः, झकारस्य अभ्यासे चर्च इति जस्त्वेन जकारः। लुटि हलिता लिटि हलिष्यति, लोटि हलतु, लङि अहलत्, विधिलिङि हलेत्, आशीर्लिङि हल्यात्, लुङि अहालीत्। अतोल्रान्तस्य इति नित्यं वृद्धिः। लिङि अहलिष्यत्। अग्रे अस्ति णल गन्धे। णोपदेशोऽयं धातुः। णोनः इति णकारस्य नकारादेशः। नल इति धातुः वर्तते गन्धने अर्थे। बन्धने इत्येके केचित् बन्धने अर्थे अपि वदन्ति। तस्य धातोः रूपाणि लटि नलति। इदानीं तु नलात् जलम् आगच्छति। तत्र गन्धे अर्थे बन्धने अर्थे वर्तते धातुः। लिटि ननाल नेलतुः नेलुः। अत्र यत्वाभ्यास लोपो भवता। अत्र आदेशः यः भवति णकारस्य नकारः, तत्र लिट् निमित्तं नास्ति। लुटि नलिता लिटि नलिष्यति, लोटि नलतु, लङि अनलत्, विधिलिङि नलेत्, आशीर्लिङि नल्यात्, लुङि अनालीत्, लिङि अनलिष्यात्। अग्रे अस्ति पल गतौ। गतौ अर्थे पल धातु। गत्यर्थकाः बहवो धातवो भवन्ति। पल धातोः रूपाणि पलति, पपाल पेलतु पेलु, पेलिथ पेलतु पेल, पपाल पपल पेलिव पेलिम। लुटि पलिता लिटि पलिष्यति, लोटि पलतु, लङि अपलत्, विधिलिङि पलेत्, आशीर्लिङि पल्यात्, लुङि अपालीत्, लिङि अपलिष्यात्। अग्रे वर्तते बल प्राणने धान्यावरोधने च। प्राणने अर्थे प्राणधारणे, अनप्राणने। तस्य धातोः रूपम् अस्ति प्र इत्युपसर्गपूर्वकस्य प्राणनं। तत्र धान्यावरोधने च, धान्यानाम् अवरोधे च। बलधातुः रूपाणि लटि बलति, लिटि बबाल बेलतुः बेलुः, बलिता बलिष्यति, बलतु अबलत्, बलेत् बल्यात्, अबालीत् अबलिष्यात्। लिटि एत्वाभ्यास लोपयोः उदाहरणानि दत्तानि बेलतुः बेलुः इत्यादि रूपेण।
पुल महत्वे, पुल धातुः महत्वे अर्थे वर्तते। रूपाणि अस्य हर्षोपधः अयं धातुः, अतः उपधायाः उकारस्य शबादौ परतः गुणो भवति। सार्वधातुकेषु लकारेषु शपि परतः, अर्धधातुकेषु लकारेषु लिटि नलि परतः, लुटि तासि परतः, लिटि स्ये प्रत्ययः श्रे प्रत्यये परतः, एवमेव लुङि सिचि परतः गुणो भवति। तर्हि रूपाणि भवन्ति लटि पोलति, लिटि पुपोल पुपुलतुः पुपुलुः, लुटि पोलिता लिटि पोलिष्यति, लोटि पोलतु, लङि अपोलत्, विधिलिङि पोलेत्, आशीर्लिङि पुल्यात्। अत्र न गुणः। यासुटः ङित्वात्, यासुट् परस्मैपदेषु धातो ङिच्च, किदाशिषि आशिषि कित् भवति। लुङि अपोलित्, लृङि अपोलिष्यत्। कुल संस्त्याने बन्धुषु च, कुल धातुः वर्तते संस्त्याने अर्थे बन्धुषु इत्यर्थे च। बन्धुस्तु क्रिया नास्ति, धातुस्तु क्रियावाचको भवति। कथं बन्धुषु इति अर्थे उक्तं, संस्त्यानं नाम किं भवति तदपि विवृणोति। संस्त्यानं संघातः, संस्त्यानम् इत्यस्य अर्थः वर्तते संघातः, अर्थात संघाती भवने अयं धातुः वर्तते। किंच बन्धुशब्दः क्रियावाचकः नास्ति, तर्हि बन्धुशब्देन कः अर्थः विवक्षितः, उच्यते बन्धुशब्देन तद् व्यापारो गृह्यते। बन्धुत्वापादको व्यापार, येन व्यापारेण बन्धुत्वम् आयाति। विवाहादिकं विवाहेन कुटुम्बयोः मध्ये बन्धुता जायते, तादृशः यः व्यापारः सः उच्यते अत्र बन्धुशब्देन। कुल धातोः रूपाणि लटि कोलति, अयमपि उदुपधः, तस्मात् उपधा गुणो भवति। लिटि चुकोला चुकुलतुः चुकुलुः, लुटि कोलिता लिटि कोलिष्यति, लोटि कोलतु, लङि अकोलत्, विधिलिङि कोलेत्, आशीर्लिङि कुल्यात्, लुङि अकोलित्, लिङि अकोलिष्यत्। अग्रे शल हुल पत्लि गतौ, त्रयः धातवः सन्ति गतौ अर्थे सर्वे सन्ति। तत्र प्रथमः शल धातुः, तालव्याधिः वर्तते, लकारान्तः। रूपाणि शलति शशाल शेलतुः शेलुः, शलिता शलिष्यति, शलतु अशलत्, शलेत् शल्यात्, अशालीत् अशलिष्यत्। अग्रे हुल धातुः, अस्य रूपाणि लटि होलति, लिटि जुहोल जुहुलतुः जुहुलुः। अग्रे होलिता होलिष्यति, होलतु अहोलत्, होलेत्, हुल्यात्, अहोलीत् अहोलिष्यत्। होली अस्मादेव धातोः पदं जायेत, होली होलिका। अग्रे अस्ति पत्लृ धातुः, अयं लृदित् वर्तते। धातौ लृकारस्य इति संज्ञा अस्ति, अनुबन्धलोपे कृते पत् इति धातुः भवति। लृदित्वस्य फलं किं भवति? लृदित्वस्य फलं वदन्तु। पुषादि द्युताद्य लृदितः परस्मैपदेषु चलेः स्थाने सिजादेशं बाधित्वा अंगादेशः। पुषादिभ्यः द्युतादिभ्यः लृद्भ्यश्च लृदिद्भ्यश्च लृदित्भ्यश्च लृत् इत् यस्य स लृदित् तेभ्यः लृदिद्भ्यो धातुभ्यः किं भवति? चलेः स्थाने अंग आदेशो भवति। लुङि लकारे फलं भविष्यति।
रूपाणि वक्तव्यानि अस्य धातोस्तु प्रयोगः बाहुल्येन भवति पतति वृक्षात् पर्णं पतति ऊर्ध्वतः अधः या गतिः सा पतनम् इत्युच्यते। आकाशे यत् उड्डयनम् उपरि गमनं तत् उत्पतनं भवति, अधः गमनं निपतनं भवति। अस्मादेव धातोः निपात शब्दः, निपतनं निपातः, निपूर्वकात् पद धातोः घञि निपात शब्दः। प्रणिपात शब्दः तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः। प्रणिपातेन, प्रणिपात शब्दः अस्मादेव धातोः आगतः। प्र इति उपसर्गपूर्वकात्, नि इति उपसर्गपूर्वकात्, पत धातोः भावे घञि, पत धातोः घञि पात शब्दः। तत्र प्र नि इति उभयोः उपसर्गयोर्योगे प्र इत्युपसर्गात् परस्य नेर्नकारस्य अणत्वं भवति। स्मर्यते अणत्वविधायकं सूत्रं स्मरन्तु, येन नेर्नकारस्य अणत्वं भवति। दीर्घं सूत्रं वर्तते। नेर गद नद पत पद घू मा स्यति हन्ति याति वाति द्राति पसाति वपति वहति शाम्यति चिनोति देग्धिषु च। किं भवति अनेन सूत्रेण? नेर्नकारस्य अणत्वं भवति। कुत्र भवति? उपसर्गस्थात् निमित्तात्, रेफात् षकारात् वा परस्य नेर्नकारस्य। पुनः कस्मिन् परतः भवति? तर्हि गदादिषु धातुषु गद नद पत, अयमस्ति पत, पद घू, भूसंज्ञकाः ये धातवः दाधा स्वरूपाः, घू मा स्था गा पा हा जहाति, गा मा घू मा स्था गा पा, नेर गद नद पत पद घू मा स्यति, गापा नहीं, स्यति सो धातु, स्यति हन्ति हन धातु, स्यति हन्ति द्राति द्रा धातु, पसाति पसा धातु, द्राति पसाति वपति वप धातु, वहति वह धातु, शाम्यति शम धातु, चिनोति ची धातु, देग्धि दिह धातु। एषु धातुषु परतः। अत्र पत धातुः परः अस्ति। पत धातुः परे नेर्नकारस्य णत्वे प्रणिपात शब्दः। प्रणिपतति अभिवादयते इत्यर्थे प्रयोगो भवति प्रणिपतति, पादयोर निपतति इत्यर्थः। तर्हि अस्य धातोः रूपाणि सर्वाणि वक्तव्यानि। लटि पतति पततः पतन्ति, पतसि पतथः पतथ, पतामि पतावः पतामः। लिटि पपात पेततुः पेतुः, पेतिथ पेतथुः पेत, पपात पपत पेतिव पेतिम। लुटि पतिता पति पतितारौ पतितारः, पतितासि पतितास्थः पतितास्थ, पतितास्मि पतितास्वः पतितास्मः। लिटि पतिष्यति पतिष्यतः पतिष्यन्ति, पतिष्यसि पतिष्यथः पतिष्यथः, पतिष्यामि पतिष्यावः पतिष्यामः। लोटि पततु पततात् पततां पतन्तु, पत पततात् पततं पतत, पतानि पताव पताम। लङि अपतत अपततं अपतन्, अपतः अपततं अपतत, अपतं अपताव अपताम। विधिलिंगी पतेत पतेतां पतेयुः, पतेः पतेतं पतेत, पतेयं पतेव पतेम। आशीर्लिंगी पत्यात् पत्यास्तां पत्यासुः, पत्याः पत्यास्तं पत्यास्त, पत्यासं पत्यास्व पत्यास्म। लुङि श्लेष स्थाने
सिजादेशं बाधित्वा लृदित्वात् अंगादेशो भवति पुषादि द्युत्याद्य लृदितः परस्मैपदे इति सूत्रेण किंच अंगि परे पतः पुम इति उल्लिखितेन सूत्रेण किं भवति धातोः पुम आगमो भवति। पतः पुम इति सूत्रे पदद्वयम् पतः इति षष्ठैकवचनान्तं पुम इति प्रथमैकवचनान्तं अत्र अंगि इति पदम् अनुवर्तनीयम् कुतः ऋडिदृशोङि गुणः इति सूत्रात्। अतः सूत्रस्य अर्थो भवति अंगि परे पतः पुमागमो भवति। अत्र अंग वर्तते अंगि परे पूर्वं पत धातुः अस्ति तस्य पुम आगमो भवति मित्वात् मिदचोन्त्यात् परः इत्यनेन पत धातु यह अच अकारः तस्मात् परः अर्थात् तकारात् पूर्वः भवति पुम। पुमि अनुबंध लोपे पकारः अवशिष्यते तर्हि किं रूपं जातम् अडागमे लुङि लकारे अपप्त पत धातुः आसीत् तत्र पकारात् पूर्वः पुम आगमः जातः तस्य पकारः आगतः त प प त पप्त इति धातु रूपं जातम्। तत्र अंग योगे पूर्व आदौ अडागमस्य अकारः ते इकारस्य लोपः तर्हि किं रूपं जातम् अपप्तत्। लुङि सर्वाणि रूपाणि वदन्तु अपप्तत् अपप्तताम् अपप्तन् अपप्तः अपप्ततम् अपप्तत अपप्तम् अपप्ताव अपप्तामा। लृङि अपतिष्यत् अपतिष्यताम् अपतिष्यन् अपतिष्यः अपतिष्यतम् अपतिष्यत अपतिष्यम् अपतिष्याव अपतिष्यामः। उल्लिखितं लुङः रूपम् अपप्तत् नेर्गद इति णत्वं स्मारितं प्रणप्तत् अपप्तत् इति लुङो रूपे प्रनि इत्युपसर्गयोर्योगे निर्नकारस्य निर्गद इति सूत्रेण अणत्वे रूपं भवति प्रणप्तत्। यथा लटि प्रणिपतति लिटि प्रणिपपात तथैव लुङि प्रणप्तत् इति रूपम्। अत्रैव विरामो भवतु। ओम शांति शांति शांति।